उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्यु मृत्युं नमाम्यहं वृत्तोत्फुल्ल विशालाक्षं विपक्षक्षयदीक्षितं निनादस्त्रस्त विश्वाण्डं विष्णुमुग्रं नमाम्यहं सर्वैरवध्यतां प्राप्तं सबलोघं दिते सुतं नखाग्रैश्चकरी चक्रे यस्तं वीरं नमाम्यहं पादावष्टब्धपातालं मूर्धाविष्टत्रिविष्टपं भुज प्रविष्टाष्टदिशं महाविष्णुं नमाम्यहं ज्योतींश्यर्केन्दुनक्षत्रज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहं सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा जानाति यो नमाम्याद्यं तमहं सर्वतो मुखं नरवत्सिंहवच्चैव रूपं यस्य महात्मनः महाशकं महादंष्ट्रं तं नृसिंहं नमाम्यहं यन्नामस्मरणाद्भीताः भूतपेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहं सर्वोऽपियं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रजा जुष्टो यस्तं भद्रं नमाम्यहं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणानपि भक्तानां नाशयेद्यस्तु मृत्यु मृत्युं नमाम्यहं नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्नुते तं नमाम्यहं दासभूता स्वतः सर्वे ह्यात्मनः परमात्मनः अतोऽहमपि ते दास इति मत्वा नमाम्यहं शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत् तस्य विद्यायुश्रीश्च वर्धते शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत् तस्य विद्यायुश्रीश्च वर्धते।